देवो विश्वहेतुर्जनाश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतिस्थिरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारश्च विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वध्येयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो विद्यावनेचरः बालो वृद्धो युवा तत्त्वगम्यः सुखो यजः अञ्जनासूनुरव्यग्रो ग्रामशान्तो धराधरः भूर्भुवः स्वर्मर्हलोको जनो लोकस्तपो व्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवो धर्मप्रतिष्ठाता रामेष्ठफल्गुणप्रियः गोष्पदीकृतवाराशि पूर्णकामोधरापतिः रक्षोघ्नपुण्डरीकाक्ष शरणागतवत्सलः जानकी प्राणदाता च रक्षप्राणापहारकः पूर्णसत्त्वपीतवासा